पादपङ्कजरजः परिमार्जितेषु चेतःसु दर्पणतलामलतां गतेषु शब्दार्थसम्पद उदारतराः स्फुरन्ति विघ्नच्छिदेस्तु भगवान् सगणाधिनाथः। अद्य मंगलाचरणकारिकायाः या वृत्तिः काव्यप्रकाशे वर्तते सा विचारणीया अस्ति। तत्र वृत्तिग्रन्थे अनेकानि वाक्यानि सन्ति। तत्र प्रथमं वाक्यं वर्तते नियतिशक्त्या नियतरूपा सुख दुख मोहस्वभावा परमाण्वाद्युपादान कर्मादि सहकारी कारण परतंत्रा षड्रसा न च हृद्यैव तैः तादृशी ब्रह्मणो निर्मितिर्निर्माणम्। इदं प्रथमं वाक्यं वर्तते। अस्मिन् वाक्ये अस्ति अथवा भवति इति क्रियापदं योजनीयं स्वयं अध्याहरणीयम्। अत्र अस्ति निर्मितिः भवति। कस्य निर्मितिः भवति? ब्रह्मणः निर्मितिः भवति निर्माणम्। ब्रह्मणः सृष्टिः भवति। अयं वर्तते वृत्तिग्रन्थः। वृत्तिग्रन्थः व्याख्यानभूतः भवति। कारिकायां पदैः योऽर्थः प्रतिपाद्यते तस्यैव अर्थस्य विवरणं वृत्तौ भवति। अत्र प्रश्नः भवति यत् वृत्तौ लिखितं वर्तते ब्रह्मणः निर्मितिः भवति, ब्रह्मणः सृष्टिः भवति। तर्हि कारिकायां किं पदं वर्तते येन ब्रह्मणः बोधः भवति? यदि ब्रह्मणः ब्रह्मनिर्मितेः वा बोधकं किमपि पदं कारिकायां यदि न भवति तदा तु अस्य वाक्यस्य वृत्तिग्रन्थत्वमेव न सम्भवति। विव्रीयमानं यत् वाक्यं भवति तद् वाक्यं यमर्थं वदति तस्यैव अर्थस्य वाक्यांतरेण विवरणत्वं भवति, विवरणं जायते। अतः कारिकायाम् अवश्यमेव किंचित् पदं भवेत् यत् पदं ब्रह्मणः बोधकं भवेत्। तत्र किं पदम् इति विचार्ये क्रियमाणे लब्धं भवति यत् कारिकायां कवेरिति पदं प्रयुक्तम्। एतत् पदविषये पूर्वमपि प्रतिपादितं। तत्र कविशब्दस्य अभिधा काव्यकर्तरि नियता, किन्तु व्यंजनया कविपदम् अत्र ब्रह्माणं बोधयति। तो व्यंजनया ब्रह्मणः प्रतीति भवति एवं ब्रह्म निर्मितिः या वर्तते सापि अत्र व्यंग्यार्थः वर्तते। एवं कारिकास्थ
कविपदेन व्यंजनावृत्त्या ब्रह्मा उपस्थाप्यते। अतः वृत्तिग्रंथे प्रथमे वाक्ये कविपद व्यंग्यार्थस्य विवरणं वर्तते। स व्यंग्यार्थः कः अस्ति इति वदति। ब्रह्मणः निर्मितिः भवति, ब्रह्मणः सृष्टिः भवति। कीदृशी वर्तते इति तस्याः विशेषणानि दीयन्ते। नियतिकृत नियम रहिताम् इति कारिकास्थं पदं वर्तते। तत्र नियति पदार्थः यः वर्तते तस्य विवरणं नियति पदेनैव कृतं। नियति शक्त्या नियत रूपा भवति ब्रह्मणः निर्मितिः। नियतिश्चासौ शक्तिः। नियतिश्चासौ शक्तिः नियति शक्तिः। नियति रूपा या वर्तते शक्तिः तया नियतं वर्तते, नियंत्रितं वर्तते रूपं स्वरूपं यस्याः सा नियत रूपा भवति ब्रह्मणः निर्मितिः। ब्रह्मणा सृष्टं यत् जगत् वर्तते तत्र यावन्तः पदार्थाः सन्ति तेषां पदार्थानां स्वरूपं नियतं वर्तते। शैवागम मते सर्वं सर्वात्मकं स्वीक्रियते। तत्र सिकतासु अपि तैलदानस्य सामर्थ्यम् अस्ति। यस्मात् कस्माच्चिदपि पदार्थात् सर्वं जनयितुं शक्यते, किन्तु नियतिदशायां पदार्थ विशेषस्य जनन शक्तिः नियता भवति। तत्र तिलादौ एव तैलजनन शक्तिः नियमिता अस्ति। सिकतादिषु वर्तमानापि तैलजनन शक्तिः तत्र नियतिदशायां कार्यं न करोति। एवं यावन्तः पदार्थाः सन्ति ब्रह्मणः सृष्टौ ते नियतिशक्त्या नियंत्रिताः सन्ति। यत्र पदमत्वं भवेत् तत्रैव सौरभविशेषः तिष्ठेत् इति नियतिकृतः नियमः वर्तते। द्रव्ये एव गुणाः भवन्ति इति नियतिकृतः नियमः वर्तते। अतः ब्रह्मणः निर्मितिः नियतिरूपया शक्त्या नियतरूपा वर्तते, नियंत्रितस्वरूपा वर्तते। तो ब्रह्मणः निर्मितिः कीदृशी वर्तते तत्र प्रथमं विशेषणम् उक्तं नियतरूपा। कया नियतरूपा? तो नियति शक्त्या नियतरूपा। पुनः ब्रह्मणः निर्मितिः कीदृशी अस्ति? तो सुख दुख मोह स्वभावा। सुखं च दुःखं च मोहश्च
इति सुख दुख मोहाः इति द्वंद्व समासः वर्तते। तदनन्तरं बहुव्रीहि समासः स्वभाव शब्देन भवति। सुख दुख मोहाः स्वभावाः यस्याः सा सुख दुख मोह स्वभावा। अत्र द्वंद्व समासे स्वभाव शब्दः अन्ते श्रूयते, अतः द्वन्द्वान्ते श्रूयमानत्वात् स्वभाव शब्दस्य प्रत्येकं योगः। अतः अत्र त्रीणि विशेषणानि भवन्ति। सुख स्वभावा, दुःख स्वभावा, मोह स्वभावा च ब्रह्मणः निर्मिति भवति। एकस्मिन्नपि पदार्थे सुख दुःख मोह स्वभावत्वं नियतं वर्तते। एका एव काचन कमनीया रमणी कस्मिंश्चित् सुखं जनयति। सा ये न प्राप्यते तत्र सा सुखं जनयति, येन सा न प्राप्यते तत्र सा दुःखं जनयति, दुःखस्य कारणं भवति। एवं च मोहस्यापि कारणं भवति, यस्य कृते सा उदासीना वर्तते। यावन्तः पदार्थाः भवन्ति तेषु सुखजनकत्वं दुःखजनकत्वं मोहजनकत्वं च ब्रह्मणः निर्मितौ भवति। सर्वे पदार्था हि त्रिगुणात्मकाः सत्वरजस तमो गुणात्मकाः सन्ति। अतः सुख दुःख मोह जनकत्वं सर्वेषु पदार्थेषु नियतं भवति। एवं सुख दुःख मोह स्वभावा इति ब्रह्म निर्मितेः द्वितीयं विशेषणं वर्तते। तृतीयं विशेषणं भवति परमाण्वाद्युपादान कर्मादि सहकारी कारण परतंत्रा। ब्रह्म निर्मितेः पृथिव्यादि रूपायाः निर्मितेः रचनायाः उपादानानि समवायी कारणानि परमाण्वादीनि सन्ति। यदि परमाणवः न भवेयुः तदा ब्रह्मा पृथिव्यादीनां निर्माणे समर्थः न भवेत्। अतः परमाण्वादयः ये सन्ति ते उपादान कारणानि सन्ति, समवायी कारणानि सन्ति। यत्र समवाय संबंधेन कार्यम् उत्पद्यते तत् समवायी कारणम् उच्यते। यथा तंतुषु पटः समवाय संबंधेन उत्पद्यते, अतः तंतवः पटस्य समवायी कारणम् इति कथ्यते।
तथैव यदि पृथिवी रचनीया द्व्यनुकं रचनीयं तर्हि परमाणवः उपादानकारणानि भवन्ति। परमाणुषु एव द्व्यनुकादयः समवायसम्बन्धेन उत्पद्यन्ते। अतः परमाण्वादीनि यानि सन्ति उपादानकारणानि आदिपदेन द्व्यनुकादयः ग्राह्याः एवं दर्शनभेदेन प्रधानादयः ग्राह्याः। यथा प्रधानम अर्थात प्रकृतिः सांख्यनये उपादान कारणम मन्यते। अतः परमाणुः आदिः येषां तानि परमाण्वादीनि यानि सन्ति उपादानानि परमाण्वाद्युपादानानि एवं अग्रे कर्म आदि येषां तानि कर्मादीनि कर्मादीनि च इमानि सहकारीणि यानि सन्ति कारणानि तेषां कारणानां परतंत्रा अधीना भवति ब्रह्मणः निर्मितिः। कर्मपदेन अत्र क्रियाग्राह्या। द्वयोः परमाण्वोः संयोगः यः भवति संयोगस्तु असमवायी कारणम उच्यते, किंतु संयोगस्य तत्कारणं परमाणुषु क्रिया भवति। क्रियावशादेव भिन्न देशस्थाः परमाणवः परस्परं संयुज्यन्ते। अतः कर्म या वर्तते क्रिया एवं आदिपदेन ईश्वरः तस्य इच्छा अदृष्टम इत्यादयः पदार्थाः गृह्यन्ते। एवं कर्मादीनि सहकारी कारणानि यानि सन्ति। एवं अत्र असमवायी कारणम् अपि आदिपदेन ग्राह्यं भवति। कर्म पंचधा भवति उत्क्षेपणादि रूपाः इति न्याय दर्शने प्रसिद्धम्। अथवा स्पंद रूपा या क्रिया सा एव एक विधा वर्तते, तस्याः एव उत्क्षेपणादयः विभागाः भेदाः भवन्ति। एवं परमाण्वादीनि यानि उपादानानि कर्मादीनि यानि सहकारीणि कारणानि सन्ति तेषां कारणानां परतंत्रा अधीना वर्तते ब्रह्मणः निर्मितिः। अत्र परमाण्वादीनि उपादानानि कर्मादीनि सहकारीणि च इति द्वंद्व समासः पूर्वं कर्तव्यः।
तदनन्तरं कारणपदेन समासः। अतः कारणपदस्य द्वन्द्वान्ते श्रूयमाणत्वात् प्रत्येकं योगः करणीयः। ततश्च परमाण्वादीनि यानि उपादानकारणानि सन्ति, कर्मादीनि यानि सहकारी कारणानि सन्ति, तेषां परतन्त्रा वर्तते ब्रह्मणा निर्मितिः। ब्रह्मा जगतः निर्माणे कारणाधीनः वर्तते। पृथिव्यादिरूपस्य जगतः सृष्टिम् असौ ब्रह्मा परमाण्वादि कारणं विना कर्तुं न शक्नोति। यथा कुम्भकारः सन्नपि मृत्तिकादीनाम् अभावे घटनिर्माणे समर्थः न भवति, स कुम्भकारः कारणाधीनः वर्तते। तथैव ब्रह्मा अपि कारणस्य अधीनः भवति। अतः ब्रह्मणः निर्मितिः या वर्तते, ब्रह्मणः सृष्टिः, ब्रह्मणा ये सृष्टाः पदार्थाः सन्ति ते कारणाधीनाः सन्ति, परमाण्वादि कारणाधीनाः सन्ति। ये कर्तृभिन्नाः सन्ति। अन्यपरतन्त्रा वर्तते ब्रह्मणः निर्मितिः। कर्तुः अन्यानि यानि सन्ति कारणानि, तदधीना सृष्टिः अस्ति। एवं ब्रह्मणो निर्मितिः, तो निर्मितेः इदं तृतीयं विशेषणं दत्तं वर्तते। चतुर्थं विशेषणं वर्तते षड्रसा। षट् रसाः सन्ति यस्याः सा षड्रसा। ब्रह्म निर्मितिः कट्वम्लादि षड्भिः एव रसैः युक्ता भवति। अतः सा षड्रसा वर्तते ब्रह्मणः निर्मितिः। अपरं विशेषणं वर्तते न च हृद्या एव तैः रसैः सा ब्रह्म निर्मितिः हृद्या एव, हृदय प्रिया एव, आह्लादिका एव न भवति। यतो हि कस्मैचित् लवणरसः रोचते, कस्मैचित् तिक्तरसः रोचते, मधुररसः रोचते। सर्वे एते षड्रसाः सर्वस्य प्रियाः न भवन्ति। अतः उक्तं कि तैः रसैः सा हृद्या एव नास्ति, अपितु दुःखजनिका अपि वर्तते, आह्लादजनिका एव नास्ति। अत्र तैः इति तत्सर्वनाम वर्तते। तेन षड्रसा इति यत् पूर्वम् उक्तं तत्र बहुव्रीहि समासे गुणीभूतः यः वर्तते रसपदार्थः स एव परामृश्यते। गुणीभूतस्यापि अर्थस्य सर्वनाम्ना परामर्शः क्वचित् भवत्येव। अतः तैः इति पदेन रसैः इति बोद्धव्यम्। तैः
रसैः षट् संख्यकैः रसैः ब्रह्मणः निर्मितिः हृद्या एव न भवति, हृदय प्रिया एव न भवति। एवं नियतिशक्त्या नियतरूपा इति एकं विशेषणं, सुख दुःख मोह स्वभावा इति द्वितीयं विशेषणं, परमाण्वाद्युपादान कर्मादि सहकारी कारण परतंत्रा इति तृतीयं विशेषणं, षड्रसा इति चतुर्थं विशेषणं, हृद्या एव इति पंचमं विशेषणम् अस्ति। एवं पृथक पृथक पंच विशेषणानि दत्तानि। ये भी विशेषणैः किं सूचितं कि ब्रह्म निर्मितौ नियति शक्ति नियत रूपत्वं वर्तते, सुख दुःख मोह स्वभावत्वं वर्तते, परमाण्वाद्युपादान कारण उपादान कर्मादि सहकारी कारण परतंत्रत्वं वर्तते, षड्रसत्वं वर्तते, सर्वरसकृताह्लादवत्वा भावश्च वर्तते। एवं एते धर्माः ब्रह्म निर्मितौ सन्ति। ते सर्वे धर्माः एकतंत्रेण तादृशी इति पदे तत्पदं यत् वर्तते तेन परामृश्यन्ते। अतः तादृशी वर्तते ब्रह्मणः निर्मितिः नियति शक्ति नियत रूपत्वादि धर्म विशिष्टा भवति ब्रह्मणः निर्मितिः। निर्मिति शब्दे प्रत्ययः कर्मणि वर्तते। अतः यत् निर्मीयते या ये पदार्था निर्मीयन्ते पृथिव्यादयः ते एव निर्मिति शब्देन अत्र उक्ताः। एवं निर्माण शब्देपि न यत् विवरणं वर्तते निर्मिति पदस्य तत्र ल्युट् प्रत्ययोपि कर्मणि इति टीकाकाराः वदन्ति। इत्थं वृत्तिग्रन्थेन मंगलाचरणस्थ कविपद पदोपस्थाप्य ब्रह्म निर्मिति पदार्थः विवृतः वर्तते। कविपदेन यः व्यङ्ग्यार्थः सूच्यते कारिकया तस्यैव विवरणम् अत्र विहितम्। एवं व्यङ्ग्यार्थः अत्र विचारितः। तदनन्तरं नियतिकृत नियम रहिताम् इति वृत्तिग्रन्थे रहित पदं प्रयुक्तं वर्तते। अर्थात नियतिकृत नियमराहित्यं वर्तते कविसृष्टौ काव्ये। तज्जः अभावः सूचितः तस्य विवरणं द्वितीयेन वाक्येन क्रियते। एतद् विलक्षणा तु कविवाङ् निर्मितिः। कवेः या निर्मितिः वर्तते सा निर्मितिः कीदृशी अस्ति तो वाग् रूपा निर्मितिः एषा वर्तते। कवेः निर्मितिः काव्य रूपा भवति। अत्र वाच अर्थात वाक् शब्देन
शब्दः अर्थः व्यापारश्च गृह्यते। माणिक्यचंद्रेण व्याख्यातं यत् वक्ति इति वाक् यः अर्थं प्रतिपादयति स वाक् अर्थात् शब्दः यः उच्यते शब्देन प्रकाश्यते बोध्यते सोऽर्थः अपि वाक् एवं वचनं वाक् अर्थात् उच्यते अनया इति वाक् अतः व्यापारः अपि अर्थः कृतः वर्तते अभिधा व्यापारः। काव्ये अभिधा व्यापारः यः भवति स तु सर्वेषां व्यापाराणाम् आधारभूतः लक्षणा भवतु व्यंजना भवतु अथवा मतांतरेण तात्पर्यवृत्ति भवतु वाक्यनिष्ठा। अतः वाक्पदेन काव्यं गृहीतं शब्दार्थ युगल रूपं तत्र व्यापारोऽपि वर्तते। अतः अभिधा व्यापारस्तु आधारभूतः वस्तुतः काव्ये व्यंजना व्यापारस्यैव प्राधान्यम्। अतः व्यंजको यौ शब्दार्थो तौ एव अत्र वाक्पदेन गृहीतो अर्थात काव्यम इत्यर्थः। तो कवेः वाग्रूपा अर्थात काव्यरूपा या भवति निर्मितिः सा कीदृशी भवति त एतद् विलक्षणा। एतस्याः विलक्षणा अस्ति। एतत् शब्देन अत्र ब्रह्मणः निर्मितिः ग्राह्या। तो ब्रह्मणः निर्मितेः विलक्षणा वर्तते कवेः वाङ्मयी निर्मितिः वाग्रूपा निर्मितिः काव्यरूपा निर्मितिः एतद् विलक्षणा अस्ति। अत्र विलक्षण पदार्थः भिन्नः ततः भिन्ना वर्तते। एषा कविवांग निर्मिति काव्यम यत् वर्तते काव्यरूपाया सृष्टिः अस्ति सा ब्रह्म निर्मितेः विलक्षणा अस्ति। अस्याः विरुद्धं लक्षणं वर्तते स्वरूपम्। यतो हि ब्रह्म निर्मितौ नियति शक्ति नियत रूपत्वं वर्तते। अत्र नियति शक्ति नियत रूपत्वस्य अभावः वर्तते। ब्रह्म निर्मितौ सुख दुख मोह स्वभावत्वं वर्तते। अत्र तु ह्लादैकमयत्वं वर्तते। अत्र तु ह्लादैकमयत्वं वर्तते। एवं परमाण्वादि कारण परतंत्रत्वं वर्तते ब्रह्म निर्मितौ तस्य अभावः कवि निर्मितौ अस्ति। तत्र ब्रह्म निर्मितौ षड्रसत्वं वर्तते। अत्र तु नवरसत्वं वर्तते। वृत्तौ उक्तं नवरसा नवरसत्वं वर्तते। तत्र ब्रह्म निर्मितौ आह्लादक सर्वरसत्वं नास्ति। सर्वे रसाः सर्वस्य कृते आह्लादकाः एव
न भवन्ति। अत्र तु आह्लादक सर्वरसत्वम अर्थात आह्लादमय सर्वरसत्वम अत्र ब्रह्म निर्मितौ अस्ति। एवं ब्रह्म निर्मितेः यत् लक्षणं वर्तते ततः ब्रह्म निर्मितेः यत् लक्षणं वर्तते स्वरूपं यत् वर्तते नियति शक्ति नियत रूपत्वादि रूपं ततः विरुद्धं लक्षणं कवि निर्मितौ अस्ति। अतः एतद् विलक्षणा वर्तते। पुनश्च विलक्षण शब्दस्य अपरं व्याख्यानम् अस्ति विशिष्टं लक्षणं यस्याः। भिन्नत्वं तु विरुद्धत्वं तु अचमत्कारिणी अपि भवितुम् अर्हति। अतः अत्र विशिष्टं लक्षणं स्वरूपं यस्याः अर्थात चमत्कारी स्वरूपं यस्याः वर्तते इति विलक्षण शब्दस्य द्विधा व्याख्यानं वर्तते। विरुद्धं भिन्नं लक्षणम् अस्याः अस्ति। ब्रह्म निर्मितेः यत् लक्षणं ततः अस्याः लक्षणं भिन्नं वर्तते। किंच ततः उत्कृष्टा वर्तते विशिष्टं स्वरूपम् अस्याः वर्तते। यतो हि कवि निर्मितिः आनंदमयी एव भवति नियतिकृत नियमाद्यभाव संपन्ना भवति च। तो एतद् विलक्षणा तु कविवाङ् निर्मितिः। ब्रह्म निर्मितेः कविवाङ् निर्मितौ चमत्कारवत्वं वर्तते विशिष्ट लक्षणत्वं वर्तते। तस्मादेव कारणात् एषा कवि निर्मितिः जयति। अग्रे वदति अतएव एषा जयति। कविवाङ् निर्मितिः अर्थात काव्यं यत् वर्तते तत् काव्यं जयति अस्मादेव कारणात्। ब्रह्म निर्मितेः भिन्नत्वात् उत्कृष्टत्वाच्च जयति सर्वोत्कर्षेण वर्तते। अतएव जयति। पुनः जयति इति पदेन जयति इति क्रियापदस्य कर्त्री अस्ति भारती। तब भारती जयति। भारत्याः जयस्य अर्थात सर्वोत्कर्षस्य कारणं किं वर्तते? तत् कारणं यत्र वर्तते तथाविध काव्य प्रकाशकत्वम् आदधति इति भारत्याः विशेषणं दत्तम् अस्ति। तो अतएव इत्यनेन ब्रह्म निर्मितेः उत्कृष्टायाः काव्यरूपायाः निर्मितेः प्रकाशकत्वात् अतएव इति पदस्य अयम् अर्थः कर्तव्यः। अतएव जयति पद कर्तृत्वं भारत्याम् आगच्छति। यतो हि वृत्तौ जयति पदस्य कर्त्री अस्ति भारती। भारती अस्ति कारिकायाम्। अतः वृत्तौ अपि कर्तृत्वं तस्याः वक्तव्यम्। तो अतएव तथाविध काव्य प्रकाशकत्वादेव सा भारती जयति। तो भारत्याः
जयस्य कारणं वर्तते तथाविध काव्य प्रकाशकत्वम्। अतः वस्तुतः काव्यस्यैव जयः। अतः एतद् विलक्षणा तु कविवाङ् निर्मितिः इत्यनेन कविवाङ् निर्मितिः जयति, काव्यं जयति, अयमपि अर्थः कर्तुं शक्यते। तत्र काव्यस्य जयस्य कारणं वर्तते नियतिकृत नियम राहित्यादिः। नियतिकृत नियम राहित्यादिः काव्यस्य जये कारणं वर्तते। भारत्या जये तु एतादृश काव्य प्रकाशकत्वम् अस्ति। अतः अग्रे उच्यते जयति जयत्यर्थेन च नमस्कारः आक्षिप्यते। जयति इति पदस्य यः वर्तते अर्थः, अर्थः अस्ति सर्वोत्कर्षः। तेन सर्वोत्कर्षरूपेण अर्थेन नमस्कारः अपि आक्षिप्यते। अत्र आक्षेपो नाम मीमांसकानाम् अर्थापत्तिः नास्ति। आक्षिप्यते इत्यस्य अर्थः वर्तते व्यज्यते, व्यञ्जनया बोध्यते। कथं जयति पदस्य अर्थः वर्तते सर्वोत्कर्षः। तो भारती कविगता, भारती काव्य प्रकाशिका, कवि बदनाम्बुरुह बद्ध विनिवेशा भारती सर्वोत्कृष्टा अस्ति। यः सर्वोत्कृष्टः भवति तं प्रति नमस्कारः सर्वेषाम् अन्येषां व्यज्यते एव। अतः नमस्कार रूपः अर्थः पूर्वं प्रतीयते। कवि सा भारती काव्य प्रकाशिका भारती सर्वैः नमस्करणीया, यतो हि सा सर्वोत्कृष्टा वर्तते, यतो हि सा ब्रह्मनिर्मितेः अपि अपेक्षया उत्कृष्टं काव्यं प्रकाशयति। अतः सर्वैः नमस्करणीया इत्यर्थः व्यञ्जनया बोध्यते। सर्वैः नमस्करणीया। तदनन्तरं पुनः व्यङ्ग्यार्थः भवति। सर्वपदार्थान्तर्गतः प्रस्तुत ग्रंथकर्ता मम्मटोपि वर्तते। अतः अहं मम्मटः अपि तां प्रति अस्मि प्रणतः। तां प्रति अहं भारतीं प्रति प्रणतः अस्मि। अहमपि भारतीं नमस्करोमि इति पारयन्तिकं वस्तु व्यज्यते। एवं अत्र जयति पदस्य वाच्यार्थः सर्वोत्कर्षः। तेन सर्वोत्कृष्टायां भारत्यां सर्वेषां नमस्कार रूपः अर्थः यः वस्तु रूपः स आक्षिप्यते, स व्यज्यते। पुनः अनेन वस्तुना व्यङ्ग्येन वस्तुना अहं मम्मटः तां प्रति प्रणतः अस्मि इति वस्तु व्यज्यते इति लभ्यते। उक्तं कि तां प्रति अहं मम्मटः प्रणतः अस्मि
इति लभ्यते व्यञ्जनया ज्ञायते इत्यर्थः। एवमत्र वृत्तिग्रन्थः अस्ति। इह त्रिविधोऽपि व्यङ्ग्यार्थः वर्तते। वस्तुरूपः, अलङ्काररूपः, रसरूपः, भावरूपः इति वक्तव्यम्। तत्र वस्तुरूपः अर्थः यत्र विद्यते इति तु प्रतिपादितं। जयति पदार्थः, जयति पदवाच्यः पदार्थः व्यञ्जकः, तेन सर्वनमस्कार रूपं वस्तु व्यज्यते। सर्वनमस्कार रूपेण वस्तुना मम्मटस्य नमस्कार रूपः अर्थः व्यज्यते। अतः वस्तु रूपो ध्वनिः अत्र अस्ति। एवं अत्र व्यतिरेकालङ्कारः व्यञ्जनया प्रतिपाद्यते। अलङ्कारध्वनिः अत्र अस्ति। उपमानात् उपमेयस्य यत्र उत्कर्षः वर्ण्यते, तो उपमानात् उपमेयस्य उत्कर्षः एव व्यतिरेक उच्यते। मम्मटेन स्वयं उक्तम्, उपमानात् यदन्यस्य व्यतिरेकः स एव सः। तो व्यतिरेक इति आधिक्यम्। उपमानात् उपमेये आधिक्ये सत्येव, उत्कर्षे सत्येव मम्मटेन व्यतिरेकालङ्कारः स्वीक्रियते। अत्र उत्कर्षस्य प्रतियोगिनी वर्तते ब्रह्मनिर्मितिः। ब्रह्मनिर्मितिः प्रसिद्धा अस्ति, अतः सा उपमानभूता वर्तते। तो उपमानभूतायाः ब्रह्मनिर्मितेः कविवाङ्निर्मितौ, कवेः वाग्रूपाया निर्मिति वर्तते काव्यं। तत्र उत्कर्षः व्यञ्जनया बोध्यते, न तु अभिधया। यत्र उपमानस्य अभिधया उपस्थितिः भवति, ततश्च उपमेयस्य उत्कर्षः प्रतिपाद्यते, तत्र व्यतिरेकालङ्कारः वाच्यः भवति। यथा अकलंकं मुखं तस्या न कलंकी विधुर्यथा। अत्र चंद्रात् नायिकायाः मुखे उत्कर्षः प्रतिपादितः अस्ति। तत्र उत्कर्षः यस्मात् वर्तते, उत्कर्षस्य प्रतियोगी यः वर्तते चंद्रः, स चंद्रपदेन अत्र अभिधया उपस्थापितः अस्ति। एवं उपमानं यत्र अभिधया उपस्थापितः भवति, ततः उत्कर्षः उपमेये प्रतिपाद्यते, तत्र व्यतिरेकालङ्कारस्य वाच्यता भवति। अत्र तु कविनिर्मितेः, उपमेयभूतायाः कविनिर्मितेः उपमानं या वर्तते ब्रह्मनिर्मितिः, सा अभिधया न उक्ता वर्तते, अभिधया उपस्थापिता नास्ति। यतो हि कविपदस्य अभिधा तत्र काव्यकर्तरी नियता वर्तते, व्यञ्जनया एव ब्रह्मणः उपस्थितिः भवति। तदनन्तरं
तन्निर्मितेः उपस्थिति भवति। अतः अत्र व्यंजनावृत्ति बोध्या या वर्तते ब्रह्मनिर्मितिः उपमानभूता, ततः कविवाङ् निर्मितौ उत्कर्षः अत्र ध्वन्यते। अतः व्यतिरेकालंकारध्वनिः वर्तते। अयं व्यतिरेकः अलंकार्यभूतः अस्ति, तथापि अलंकार शब्देन उच्यते। प्राधान्येन व्यज्यमानः अलंकारः वस्तुतः शोभाकारणं न भवति। स्वयं स अलंकर्तुं योग्यः अलंकार्यः प्रधानभूतः भवति। तथापि ब्राह्मणश्रमणन्यायेन अयम् अलंकार एव उच्यते। यथा कश्चित् ब्राह्मणः श्रमणः संपद्यते, तत्र अन्येभ्यः श्रमणेभ्यः भेदस्य बोधाय श्रमणभूते तस्मिन् ब्राह्मणे ब्राह्मण इति शब्दः प्रयुज्यते। अयं ब्राह्मणः, यद्यपि तदानीं ब्राह्मणत्वं नास्ति, श्रमणदशायां ब्राह्मणत्वं नास्ति त्यक्तं, तथैव अत्र व्यतिरेकालंकारः यः वर्तते स्वोलंकार्यः वर्तते। तथापि ब्राह्मणश्रमणन्यायेन अलंकार शब्देन अयं व्यपदिश्यते। एवं वस्तुध्वनिः अस्ति, व्यतिरेकालंकारध्वनिः वर्तते। किंच मम्मटे भारतीं प्रति रतिः अस्ति, तो अर्थः भारती विषया मम्मटे विद्यमाना रतिः अत्र व्यज्यते। तो देवादि विषया रतिः भावः उच्यते। भावोपि रस शब्देन उच्यते। अतः भावध्वनि रसध्वनिः अपि अत्र अस्ति। एवं त्रिविधोपि ध्वनिः अस्मिन् मंगलाचरणे विद्यते। मंगलपद्यस्य एतत् यद् व्याख्यानं कृतं, तत् एकं व्याख्यानं वर्तते, यत्र कवेः इति पदस्य सम्बन्धः निर्मितिम् इति पदेन क्रियते। तर्हि कवेः निर्मितिम् आदधति इत्याश्रित्य व्याख्यानम् एकं भवति। अपरं व्याख्यानं लभ्यते कि कवेः इत्यस्य सम्बन्धः भारत्या क्रियते, कि कवेः भारती जयति। अतः कविपद सान्निध्यात् अत्र भारती पदस्य काव्यम् अर्थः कृतः वर्तते। तो कवेः भारती जयति अर्थात काव्यं जयति। तर्हि काव्यं किं करोति? भारती पदस्य अर्थस्तु जातः काव्यं। तर्हि काव्यं निर्मितिं प्रकाशयति, अर्थान् प्रकाशयति। कीदृशान् अर्थान् प्रकाशयति? कीदृशान् वाक्यार्थान् प्रकाशयति? यत्र नियतिकृतनियमा भावादिः भवति, ह्लादैकमयता भवति। एवं प्रकारेणापि अस्य व्याख्यानं लभ्यते। अस्तु, एवं यदि विचारयामः तर्हि व्यतिरेकः यः ध्वन्यते स तु प्रथमः व्यतिरेकः भवति काव्ये ब्रह्मनिर्मितेः उत्कर्षः। पुनश्च कविगता जा भारती सा
एवं विधम अर्थम प्रकाशयति काव्यरूपम प्रकाशयति अतः अपरः व्यतिरेकः भवति कविनिष्ठाया भारती सा ब्रह्मनिष्ठ भारत्यपेक्षया या भारती ब्रह्मणा जगत् प्रकाशयति तस्याः भारत्याः अपेक्षया कविनिष्ठाया भारती वर्तते सा उत्कृष्टा वर्तते इति द्वितीयः व्यतिरेकः भवति। एवं च ब्रह्मणः अपेक्षया कविरूपः कविः यः वर्तते स उत्कृष्टः वर्तते अतः कवौ उत्कर्षः प्रतीयते। इत्थं ब्रह्मनिर्मितेः काव्यनिर्मितो उत्कर्षः कविभारत्यां ब्रह्मभारत्यपेक्षया उत्कर्षः कवौ च ब्रह्मणः अपेक्षया उत्कर्षः। एवं त्रिविधः व्यतिरेकः अत्र विद्यते इति विविधासु टीकासु प्रतिपादितम् अस्ति, किन्तु एकं व्याख्यानम् आश्रित्य प्रधानरूपेण अत्र प्रतिपादितं कविशब्दः निर्मितिपदार्थेन सह योजितः। इत्थं मंगलाचरणे मम्मटेन काव्यस्वरूपम् अपि सूचितम्। शब्दार्थौ काव्यम कीदृशौ शब्दार्थौ तो नियतिकृत नियम रहितौ ह्लादैकमयौ अनन्य परतंत्रौ माने प्रतिभा मात्र प्रकाश्यौ नवरसौ नवरस व्यंजकौ और हृदय नवरस रुचिरौ शब्दार्थौ काव्यम इति काव्यलक्षणम् अपि अत्र सूचितम्। अत्र काव्यप्रकाशे काव्यं विचारणीयं वर्तते, अतः काव्यरूपं वस्तु सूचितं वस्तु निर्देशात्मकम् अपि मंगलं वर्तते। एवं व्यंजनया नमस्कारस्य सूचनात् नमस्कारात्मकम् अपि एतत् मंगलं वर्तते इत्येवमादि बहु विचारयितुम् अत्र शक्यते।